ॐ अस्य श्रीसुदर्शनकवचमहामन्त्रस्य नारायण ऋषिः श्रीसुदर्शनो देवता गायत्री छन्दः दुष्टं धारयतीति कीलकं हन हन त्विष इति बीजं सर्वशत्रुक्षयार्धे सुदर्शनस्तोत्रपाठे विनियोगः ऋष्यादिन्यासः ॐ नारायण ऋषये नमः शिरसि ॐ गायत्री छन्दसे नमः मुखे ॐ दुष्टं धारयतीति कीलकाय नमः हृदये ॐ ह्रां ह्रीं ह्रूं द्विष इति बीजाय नमः गुह्ये ॐ सुदर्शने ज्वलत्पावकसङ्कासेति कीलकाय नमः सर्वाङ्गे करन्यासः ॐ नारायण ऋषये नमः ॐ ध्यानं सुदर्शनं महावेगं गोविन्दस्य प्रियायुधं ज्वलत्पावकसङ्कासं सर्वशत्रुविनाशनं कृष्णप्राप्तिकरं सस्वद्भक्तानां भयभञ्जनं सङ्ग्रामे जयदं तस्मात् ध्याये देवं सुदर्शनम् अधमन्त्रः ॐ ह्रां ह्रीं ह्रूं नमो भगवते भो भो सुदर्शनचक्रं दुष्टं धारय धारय दुरितं हन हन पापं मद मद आरोग्यं कुरु कुरु हुं फट् स्वाहा ॐ सुदर्शनमहामन्त्रं वल्लभेन प्रकाशितं वैष्णवानां हि रक्षार्थं वैष्णवानां हिताय च यन्त्रमध्ये विरूप्यं च चक्राकारं च लिख्यते उत्तरागर्भरक्षी च परीक्षितहिते रतः ब्रह्मास्त्रवारणं चैव भक्तानां भयनाशनं वदं च दुष्टदैत्यानां खण्डं खण्डं च कारकः वैष्णवानां हितार्थाय चक्रं धारयते हरिः पीताम्बरपरब्रह्मा वनमाली गदाधरः कोटिकन्दर्पलावण्यो गोपीनां प्राणदायकः श्रीवल्लभकृपानादो गिरीन्द्रशत्रुमर्दनः दावाग्निदर्पहर्ता च गोपीभयनिवारकः गोपालो गोपिकन्याभिः समावृत्तो तिष्ठते विद्वग्नप्रकाशी च रामकृष्णजगन्मयः गोपिका सताकीर्णो वेणुनादवतत्परः कामरूपी कलावांश्च कामिनां कामदो विभुः मन्मथो मधुरानाथो माधवो मकरध्वजः श्रीधरः श्रीकरः श्रीशः श्रीनिवासः सतां गतिः भूतीशो भूतिधो विष्णुर्भूधरो भूतभावनः सर्वदुःखहरो वीरो दुष्टदानवनाशनः श्रीनृसिंहो महाविष्णुः महादित्यस्य तेजसः वादिनां दयया नित्यं प्रणवो ज्योतिरूपकः भानुकोटिप्रकाशी च निश्चितार्थस्वरूपकः भक्तप्रियपद्मनेत्रो भक्तानां वाञ्छितप्रदः हृदि कृष्णो मुखे कृष्णो नेत्रकृष्णस्वरूपकः भक्तिप्रियश्च श्रीकृष्ण सर्वं कृष्णमयं जगत् अकालमृत्यु यमाहूतो भूतप्रोतेन दृश्यते पिशाचाराक्षसाश्चैव हृदि रोगाश्च दारुणाः भूचारके च राः सर्वे डाकिनी शाकिनी तथा नाटकं चेटकं चैव चलं चिन्द्रिं च दृश्यते अकाले मरणं तस्य शोकदुःखं न लभ्यते सर्वविघ्नाक्षयं यान्ति
रक्ष मां गोपिकाप्रिया भयं दावाग्निचोराणां विग्रहे राजसङ्कटे व्याळव्याघ्रमहाशत्रु वैरिबन्धो न लभ्यते आदिव्याधिहरं चैव ग्रहपीडाविनाशनं सङ्ग्रामे च जयं तस्मात् ध्यायेद्देवं सुदर्शनम्। ॐ श्रीविष्णुरूपाय नमः शिवाय। ॐ अस्य श्रीसुदर्शनकवचमहामन्त्रस्य नारायण ऋषिः श्रीसुदर्शनो देवता गायत्री छन्दः दुष्टं धारयतीति कीलकं हन हन त्विष इति बीजं सर्वशत्रुक्षयार्धे सुदर्शनस्तोत्रपाठे विनियोगः ऋष्यादिन्यासः। ॐ नारायण ऋषये नमः शिरसि, ॐ गायत्री छन्दसे नमः मुखे, ॐ दुष्टं धारयतीति कीलकाय नमः हृदये, ॐ ह्रां ह्रीं ह्रूं द्विष इति बीजाय नमः गुह्ये, ॐ सुदर्शने ज्वलत्पावकसङ्कासेति कीलकाय नमः सर्वाङ्गे करं न्यासः। ॐ नारायण ऋषये नमः। ॐ ध्यानं सुदर्शनं महावेगं गोविन्दस्य प्रियायुधं ज्वलत्पावकसङ्कासं सर्वशत्रुविनाशनं कृष्णप्राप्तिकरं सस्वद्भक्तानां भयभञ्जनं सङ्ग्रामे जयदं तस्मात् ध्यायेदेवं सुदर्शनम्। अधमन्त्रः ॐ ह्रां ह्रीं ह्रूं नमो भगवते भो भो सुदर्शनचक्रं दुष्टं धारय धारय दुरितं हन हन पापं मद मद आरोग्यं कुरु कुरु हुं फट् स्वाहा। ॐ सुदर्शनमहामन्त्रं वल्लभेन प्रकाशितं वैष्णवानां हि रक्षार्थं वैष्णवानां हिताय च यन्त्रमध्ये विरूप्यं च चक्राकारं च लिख्यते उत्तरागर्भरक्षी च परीक्षितहिते रतः ब्रह्मास्त्रवारणं चैव भक्तानां भयनाशनं वदं च दुष्टदैत्यानां खण्डं खण्डं च कारकः वैष्णवानां हितार्थाय चक्रं धारयते हरिः पीताम्बरः परब्रह्मा वनमाली गदाधरः कोटिकन्दर्पलावण्यो गोपीनां प्राणदायकः श्रीवल्लभकृपानादो गिरीन्द्रशत्रुमर्दनः दावाग्निदर्पहर्ता च गोपीभयनिवारकः गोपालो गोपिकन्याभिः समावृत्तोऽधितिष्ठते विद्वग्नप्रकाशी च रामकृष्णजगन्मयः गोपिका सताकीर्णो वेणुनादवतत्परः कामरूपी कलावांश्च कामिनां कामदो विभुः मन्मथो मधुरानाथो माधवो मकरध्वजः श्रीधरः श्रीकरः श्रीशः श्रीनिवासः सतां गतिः भूतीशो भूतिधो विष्णुर्भूधरो भूतभावनः सर्वदुःखहरो वीरो दुष्टदानवनाशनः श्रीनृसिंहो महाविष्णुः महादित्यस्य तेजसः वादिनां दयया नित्यं प्रणवो ज्योतिरूपकः भानुकोटिप्रकाशी च निश्चितार्थस्वरूपकः भक्तप्रियपद्मनेत्रो भक्तानां वाञ्छितप्रदः हृदि कृष्णो मुखे कृष्णो नेत्रकृष्णस्वरूपकः भक्तिप्रियश्च श्रीकृष्ण सर्वं कृष्णमयं जगत्
अकालमृत्यु यमाहूतो भूतप्रोतेन दृश्यते पिशाचाराक्षसाश्चैव हृदिरोगाच्च दारुणाः भूचारकेचरः सर्वे डाकिनी शाकिनी तथा नाटकं चेटकं चैव चलं चिन्द्रिं च दृश्यते अकाले मरणं तस्य शोकदुःखं न लभ्यते सर्वविघ्नाक्षयं यान्ति रक्ष मां गोपिका प्रिया भयं दावाग्निचोराणां विग्रहे राजसङ्कटे व्याळव्याघ्रमहाशत्रु वैरिबन्धो न लभ्यते आदिव्याधिहरं चैव ग्रहपीडाविनाशनं सङ्ग्रामे च जयं तस्मात् ध्यायेद्देवं सुदर्शनम्। ॐ श्रीविष्णुरूपाय नमः शिवाय।